ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात प्रसारणे देशस्य सामूहिक प्रयासानां वार्ता, देशस्य उपलब्धीनां वार्ता, प्रत्येकं जनस्य सामर्थ्य विषयिणी वार्ता। मन की बात कार्यक्रमे देशस्य युवस्वप्नानां किंच देशस्य नागरिकाणाम् आकांक्षा विषयिणी वार्ता। अहं सम्पूर्णे मासे मन की बात इत्येतदर्थं प्रतीक्षे, येन भवद्भिः सह अहं साक्षात् संवादं कर्तुं शक्नुयाम्। अतिमात्रं सन्देशाः आयान्ति। मम पूर्णप्रयासः भवति यत् अधिकाधिकान् सन्देशान् पठेयम् अथ भवतां परामर्शान् विचारयेयम्। सखायः अद्य विशिष्टं किञ्चन दिनमस्ति। अद्य एनसीसी इत्याख्यः दिवसः अस्ति। एनसीसी इति नेशनल कैडेट कोर श्रवणमात्रेण वयं विद्यालयीयान् महाविद्यालयीयान् च दिवसान् स्मरामः। अहं स्वयमपि एनसीसी कैडेट इति आसम्, अतएव सविश्वासं वक्तुम् अर्हामि यत् ततः प्राप्तः अनुभवः मत्कृते बहुमूल्यः अस्ति। एनसीसी इत्येतत् युवसु अनुशासनं, नेतृत्वं, सेवाभावनां च जनयति। भवद्भिः स्वस्थानेषु सामान्यतः दृष्टम् एव स्यात्, यदा कदापि आपत्स्थितिः भवति नाम जलौघः भवतु, भूकम्पनं वा भवतु वा काचित् दुर्घटना, सहायतार्थं तत्र एनसीसी इत्येतस्य युवानः अवश्यम् उपस्थिताः भवन्ति। अद्यत्वे देशे एनसीसी इत्येतस्य दृढीकरणार्थं सततं कार्यं प्रवर्तते। 14,द्विसहस्रतमे वर्षे प्रायः 14,00,000 युवानः एनसीसी इत्येतेन सम्बद्धाः आसन्। अधुना च 14,द्विसहस्रतमे वर्षे 20,00,000 युवानः अत्र विद्यन्ते। पूर्वापेक्षया 5,000 नूतनेषु विद्यालयेषु महाविद्यालयेषु च एनसीसी इत्येषः प्रकल्पः अधुना उपलब्धः अस्ति। विशिष्टम् इदम् अपि यत् पूर्वम् एनसीसी इत्यत्र गर्ल्स् कैडेट्स् इत्येतासां युवतीनां संख्या प्रायः प्रतिशतं 25 भवति स्म। परम् अधुना तु एषा संख्या अभिवृद्ध्य प्रतिशतं 40 जाता। देशस्य सीमावर्ती क्षेत्रेषु निवसतां यूनाम् अधिकाधिकम् एनसीसी इत्यत्र प्रवेशः स्यात्, एतदर्थम् अभियानम् अनवरतं प्रवर्तते। अधिकाधिकाः युवानः नेशनल कैडेट कोर इत्यनेन सम्बद्धाः भवन्तु इति अहं साग्रहं निवेदयामि। अग्रे भवन्तः यस्मिन् कस्मिन्नपि क्षेत्रे उद्योगिनः भवेयुः, एनसीसी इत्यस्य प्रशिक्षणं तु भवतां व्यक्तित्वनिर्माणे अत्यन्तं सहयोगी भविष्यति। सखायः विकसितभारतस्य निर्माणे यूनां प्रमुखा भूमिका अस्ति। युवमनांसि यदा एकत्रीभूय देशस्य भविष्याय विचारयन्ति, तदा निश्चितरूपेण अद्भुतं किमपि साधयन्ति। भवन्तः जानन्ति एव, जान्युआरी मासस्य 12 दिनाङ्के स्वामिनः विवेकानन्दवर्यस्य जन्मजयन्त्यां देशः युवदिवसम् आचरति। आगामिनि वर्षे स्वामिनः विवेकानन्दस्य 62तमी जन्मजयन्ती अस्ति। एतस्मिन् क्रमे एषः कार्यक्रमः विशिष्टरीत्या आचरिष्यते। एतदन्तर्गतं जान्युआरी मासे 11-12 दिनाङ्कयोः दिल्ली स्थिते भारतमण्डपम् इत्यत्र युवविचारपरः महाकुम्भः आयोक्ष्यते। एतस्य च पदक्रमस्य नाम विकसित भारत यंग लीडर्स डायलॉग इति भवेत्। आभारतं कोटिशः युवानः अत्र सहभागिनो भवेयुः। ग्राम नगर जनपद राज्येभ्यः चिताः 2,000 युवानः भारतमण्डपम् इत्यत्र विकसित भारत यंग लीडर्स डायलॉग इत्येतदर्थं समवेताः भवेयुः। स्मरेयुः भवन्तः, अहं रक्तदुर्गस्य प्राचीरतः तादृशान् युवानः राजनीतिक्षेत्रम् आगन्तुम् आहूतवान् आसम्, येषां कुटुम्बे कश्चन अपि जनः राजनीतिक्षेत्रीयः न भवेत्। एतादृशान् 1,00,000 यूनः राजनीतिक्षेत्रेण संयोजयितुं देशे विभिन्नप्रकारकाणि विशेषाभियानानि सञ्चालयिष्यन्ते। विकसित भारत यंग लीडर्स डायलॉग इत्येषः अपि एतेषु एव अन्वितः कश्चन प्रयासः अस्ति। एतस्मिन् कार्यक्रमे देशविदेशेभ्यः विशेषज्ञाः आगच्छेयुः। अनेके लब्धप्रतिष्ठिताः
राष्ट्रियाः अन्ताराष्ट्रियाः च जनाः अपि भवेयुः। अहमपि एतस्मिन् कार्यक्रमे अधिकाधिकं कालम् उपस्थितः भवेयम्। युवानः तत्र साक्षात् अस्मत्समक्षं स्वीयविचाराणाम् उपस्थापनपरम् अवसरं प्राप्नुयुः। एतेषां विचारैः परामर्शैः वा देशः कथम् अग्रे नेतव्यः, कथं मार्गदर्शिका निर्मिता भवेत् इत्येतस्य सर्वस्य अपि योजना तत्र करिष्यते। तर्हि भवन्तः अपि सिद्धाः भवन्तु, ये खलु भारतस्य भविष्यनिर्मातारः सन्ति, ये देशस्य भविष्यभूताः सन्ति। तेभ्यः सर्वेभ्यः एषः महान् अवसरः आगम्यमानः अस्ति। आयान्तु, मिलित्वा देशं रचयेम, देशं च विकसितं कुर्याम। मम प्रियाः देशवासिनः, मन की बात प्रसारणे वयं बहुधा एतादृशानां यूनां विषये चर्चयामः ये निस्वार्थभावेन समाजस्य कृते कार्यं कुर्वाणाः सन्ति। कतिपय युवानः जनानां सामान्यसमस्यानां समाधानार्थं सप्रयासाः सन्ति। वयम् आत्मानं परितः पश्यामः चेत् तर्हि एतादृशाः अनेके जनाः दृश्यन्ते ये यथा कथञ्चित् साहाय्यम् अपेक्षन्ते, कामपि सूचनां कामयन्ते। मया एतद् ज्ञात्वा सुखम् अनुभूतं यद् अनेकैः युवभिः सामूहिकरूपेण अस्याः समस्यायाः अपि समाधानार्थं प्रयासः विहितः। यथा लखनऊ वास्तव्यः वीरेन्द्रः अस्ति, एषः वृद्धजनेभ्यः अंकीयं जीवनप्रमाणपत्रम् उपपादयितुं साहाय्यं करोति। भवद्भ्यः ज्ञातं भवेत् यन्नियमतः सर्वैः उत्तरवेतनभोक्तृभिः वर्षे एकवारं जीवनप्रमाणपत्रं दातव्यं भवति। 14 द्विसहस्रवर्षपर्यन्तम् एतस्य प्रक्रिया आसीत् यत् वृद्धजनैः स्वयमेव धनागारेषु गत्वा प्रमाणपत्रं निक्षेपणीयम्। भवन्तः चिन्तितुं शक्नुवन्ति यद् अनेन वृद्धजनैः कीदृशम् असौविध्यं सम्मुखीक्रियते स्म। अधुना एषा व्यवस्था परिवर्तिता अस्ति। साम्प्रतम् अंकीय जीवन प्रमाणपत्र प्रदानेन एषा प्रक्रिया अति सरला संजाता अस्ति। वृद्धैः धनागारेषु गन्तव्यं नास्ति। प्रविधिकारणेन वृद्धेभ्यः कापि समस्या न स्यात् इत्यस्मिन् वीरेन्द्रसदृशानां यूनां महती भूमिका अस्ति। असौ स्वीये क्षेत्रे वृद्धान् विषयेऽस्मिन् अवगतान् अपि करोति। इतः परमपि असौ वृद्धजनान् प्रविधिप्रवीणान् करोति। एतादृशैः एव प्रयासैः अंकीय जीवन प्रमाणपत्राधिगन्तॄणां संख्या 80 लक्षाधिका संजाता अस्ति। एतेषु 2 लक्षाधिकानां वृद्धानाम् अवस्था 80 वर्षाधिका अस्ति। सखायाः अनेकेषु नगरेषु युवानः वयोवृद्धान् अपि अंकीयावर्तने प्रतिभागिनः कर्तुम् अग्रेसरन्ति। भोपालस्य महेशेन स्वीय वास्तव्येभ्यः अनेकेभ्यः वृद्धजनेभ्यः चलभाषयन्त्रेण धनप्रेषणं शिक्षितमस्ति। एते वृद्धजनाः पाटविकं चलभाषयन्त्रं तु धारयन्ति स्म, परं तस्य समुचितप्रयोगस्य ज्ञापकः कोऽपि नासीत्। वृद्धान् अंकीय निग्रहणात् परिरक्षितुमपि अनेके युवानः सम्मुखम् आगताः वर्तन्ते। अहमदाबादस्य राजीवः जनान् अंकीय निग्रहणस्य आशंकां प्रति सचेतान् करोति। मया विगते मन की बात सत्रे अंकीय निग्रहणस्य चर्चा विहिता आसीत्। एतादृशानाम् अपराधानां सर्वाधिकाः पीडिताः वृद्धजनाः एव भवन्ति। अस्यां स्थितौ अस्माकं सर्वेषां दायित्वमस्ति यत् तान् सांगणिकप्रवञ्चनाभिः रक्षितुं साहाय्यं कुर्याम। अस्माभिः जनेभ्यः पुनः पुनः सूचनीयमस्ति यत् शासकीयव्यवस्थायाम् अंकीय निग्रहणसदृशं किमपि प्रावधानं नास्ति। एतत् नितान्तम् अलिकं जनलुण्ठितं रचितं कपटयन्त्रमस्ति। अहं प्रसन्नोऽस्मि यदस्माकं युवमित्राण्यपि पूर्णसंवेदनया अस्मिन् कार्ये संलिप्ताः भवन्ति, अन्याश्चापि प्रेरयन्ति। मम प्रियाः देशवासिनः, अद्यत्वे बालशिक्षायां विविधप्रयोगाः विधीयन्ते। प्रयासः अस्ति यदस्माकं बालेषु सृजनशक्तिः अधिकतरा वर्धेत, पुस्तकानां च प्रति आकर्षणम् एधेत। एतदपि कथ्यते यत् पुस्तकानि मनुष्याणां परममित्राणि भवन्ति। येषां मैत्रीं सुदृढां कर्तुं पुस्तकालयात् श्रेष्ठतरं स्थानं किं भवितुमर्हति। अहं चेन्नईतः एकम् उदाहरणं भवद्भिः संविभाजयितुम् इच्छामि। अत्र बालकानां कृते एतादृशः पुस्तकालयः सज्जितः यद्धि सृजनशीलतायाः अधिगमस्य च केन्द्रं सञ्जातमस्ति।
एषः प्रकृत अरिवगम् इति नाम्ना प्रसिद्धः अस्ति। अस्य पुस्तकालयस्य विचारः प्रविधि जगति सुख्यातस्य श्रीरामगोपालन् वर्यस्य अवदानमस्ति। विदेशे स्वीयकार्यावधौ सः सद्यस्तन प्रविद्या सम्बद्धः अवर्तत। सहैव च बालेषु पठनाधिगमयोः अभ्यासविकासस्य विषयेऽपि चिन्तातुरः अवर्तत। भारतं प्रत्यागत्य तेन प्रकृत अरिवगं सज्जीकृतम्। एतस्मिन् 3,000 पुस्तकानि सन्ति, येषां पठनार्थं बालेषु स्पर्धा सञ्चलति। पुस्तकेभ्यः परमपि अस्मिन् पुस्तकालये आयोज्यमानाः बहुविधाः क्रियाविधयः अपि बालकान् आकर्षयन्ति। कथासत्रं भवतु, कलाकार्यशालाः वा, स्मृतिप्रशिक्षणवर्गाः भवन्तु, यन्त्रभृत्यशास्त्रस्य पाठः वा स्यात् अथवा जनसम्भाषणसत्राणि, अत्र सर्वेषां कृते किमपि अवश्यमस्ति यत् तेभ्यः रुचिकरं भवति। सखायः हैदराबादे फूड फॉर थॉट फाउंडेशन इत्यनेन अन्येपि श्रेष्ठ पुस्तकालयाः स्थापिताः सन्ति। एतेषामपि प्रयासः अस्ति यत् बालेभ्यः अधिकाधिकेषु विषयेषु गभीराध्ययनार्थं पुस्तकानि उपलब्धानि भवन्तु। बिहारे गोपालगंजस्य प्रयोगपुस्तकालयस्य चर्चा तु समीपस्थेषु अनेकेषु नगरेषु जायते। अनेन पुस्तकालयेन प्रायः 12 ग्रामाणां युवभ्यः पुस्तकपठनस्य सुविधा उपलब्धा अस्ति। सहैव एषः पुस्तकालयः अध्ययने सहायिकाः अन्याः सुविधाः अपि उपपादयति। केचन पुस्तकालयाः तु प्रतियोगिपरीक्षाणां सज्जतायै विद्यार्थिनां कृते अतीव उपयोगिनः वर्तन्ते। एतद्दर्शनं वस्तुतः अतीव सुखदमस्ति यत् समाजं शक्तं कर्तुम् अद्य पुस्तकालयानां श्रेष्ठोपयोगः विधीयते। भवन्तः अपि पुस्तकैः साकं मैत्रीं विवर्धयन्तु, पश्यन्तु च यत् कथं भवतां जीवनेषु परिवर्तनम् आयाति। मम प्रियाः देशवासिनः, अहं परश्वः रात्रावेव दक्षिण अमेरिकायाः गयानादेशात् प्रत्यागतोऽस्मि। भारतात् सहस्राधिकं किलोमीटर दूरं गयानादेशेऽपि लघुभारतं निवसति। प्रायः 80-100 वर्षपूर्वं भारतात् जनाः क्षेत्रेषु श्रमिकवृत्त्यै अन्येभ्यश्च कार्येभ्यः गयानादेशं नीताः आसन्। अद्य गयानादेशे भारतीयमूलीयाः जनाः शिक्षा, राजनीति, व्यापार, संस्कृत्यादिषु क्षेत्रेषु नेतृत्वं कुर्वाणाः वर्तन्ते। गयाना राष्ट्रपति डॉक्टर इरफान अली चापि भारतमूलीयः अस्ति, यो हि आत्मनः भारतीयदायं प्रति गर्वितः वर्तते। यदाहं गयानादेशे आसं तदा मम मनसि विचारः आगतः यन्मया मन की बात प्रसारणे भवद्भिः संविभाज्यते। गयानादेशमिव विश्वस्य 10 देशेषु कोटिशः भारतीयाः निवसन्ति। तेषां पूर्वजानां 2-3 शताब्दपूर्ववत्यः कथा वर्तन्ते। अपि भवन्तः तादृशीः कथाः अन्वेष्टुं शक्नुवन्ति यत् कथं प्रवासी भारतीयैः विभिन्नदेशेषु स्वीयाभिज्ञानं स्थापितमासीत्, कथं तैः तत्रत्येषु स्वातन्त्र्यसङ्घर्षेषु भागः गृहीतः, कथम् आत्मीयं जीवद्भारतीयदायं सन्धारितम्। अहमिच्छामि यत् भवन्तः एतादृशीनां सत्यकथानाम् अन्वेषणं कृत्वा मया सह नमो ऐप् माध्यमेन संविभाजयन्तु। भवन्तः एतेषां संविभाजनं माइगोव अपि च #Indian Diaspora Stories इत्यनेन साकमपि कर्तुमर्हन्ति। सखायः ओमान देशे विधीयमाना एका असाधारण परियोजना अपि भवद्भ्यः अतीव रुचिकरा भविष्यति। अनेके भारतीय परिवाराः शताब्देभ्यः ओमान देशे निवसन्ति। तेषाम् अधिकांशः गुजरात देशस्य कच्छतः आगत्य निवसति। एतैः व्यापारस्य महत्वपूर्णानि सूत्राणि सज्जितानि आसन्। अद्य ते ओमानीं नागरिकतां धारयन्ति, परं भारतभावः तेषां हृदयेषु निवसति। ओमान देशे भारतीय दूतावासस्य, भारतस्य राष्ट्रीय अभिलेखागारस्य च सहकारेण एकेन दलेन एतेषां परिवाराणाम् इतिहासं संरक्षितुं कार्यम् आरब्धमस्ति। अस्मिन् अभियाने अद्यावधौ सहस्राणि परिपत्राणि संगृहीतानि सन्ति। एतेषु दैनन्दिन्यः लेखापुस्तकानि, आयव्ययविवरणानि, पत्राणि, तारपत्राणि च वर्तन्ते। एतेषु कानिचित् प्रपत्राणि तु 38-18-शततमवर्षस्य अपि वर्तन्ते। एतानि प्रपत्राणि भावपूर्णानि सन्ति।
वर्षेभ्यः पूर्वं यदा ते ओमानदेशं प्राप्तवन्तः तदा कीदृशं जीवनं यापयन्ति स्म, कथं सुखदुःखानां सम्मुखीकरणं तैः विहितम्, ओमानजनैः साकं सम्बन्धाः कथम् अभिवर्धिता, एतत् सर्वम् एतेषां प्रपत्राणाम् अङ्गरूपमस्ति। मौखिकेतिहासपरियोजनापि अस्याभियानस्य महत्त्वपूर्णः आधारः अस्ति। अस्मिन् अभियाने तत्रत्यैः वरिष्ठजनैः स्वीयानुभवाः सभाजिताः वर्तन्ते। एतैः जनैः तत्र स्वीयनिवासादिभिः सम्बद्धं विवरणं विस्तरेण व्याख्यातमस्ति। सखायः भारतेऽपि एतादृशी मौखिकेतिहासपरियोजना प्रचलति। अस्याः परियोजनायाः अन्तर्गतम् इतिहासज्ञाः देशस्य विभाजनकाले पीडितानाम् अनुभवानां सङ्ग्रहकार्ये लग्नाः वर्तन्ते। अधुना देशे अत्यल्पाः जनाः अवशिष्टाः सन्ति, यैः विभाजनस्य विभीषिका सम्मुखीकृता आसीत्। अस्यां स्थितौ एषः प्रयासः महत्त्वपूर्णः सञ्जातः। मित्राणि, यः देशः यत् स्थानं च स्वस्य इतिहासस्य संरक्षणं करोति तस्य भविष्यमपि सुरक्षितं भवति। एतादृशेन चिन्तनेन सह एकः सत्प्रयासः आचरितोऽस्ति, यस्मिन् ग्रामाणाम् इतिहासस्य संरक्षणात्मिका एका निर्देशिका निर्मिता अस्ति। भारतस्य प्राचीनसामर्थ्येन सम्बद्धायाः समुद्रयात्रायाः साक्ष्याणां संरक्षणार्थमपि देशे अभियानं प्रचलति। अस्मिन्नेव सन्दर्भे लोथलनगरे विशालः सङ्ग्रहालयः अपि निर्मीयते। एतदतिरिच्य यदि भवतः संज्ञाने कापि पाण्डुलिपिः, कोऽपि ऐतिहासिकलेखः, कापि हस्तलिखिता प्रतिलिपि वा अस्ति चेत् अपि भवान् तत् भारतस्य राष्ट्रीय अभिलेखागारस्य साहाय्येन रक्षितुं शक्नोति। मित्राणि, अहं स्लोवाकिया देशे एतादृशस्य अन्यस्य प्रयासस्य विषये ज्ञातवान्, यः अस्माकं संस्कृतेः संरक्षणेन परिवर्धनेन च सम्बद्धः अस्ति। अत्र प्रथमवारम् अस्माकम् उपनिषदां स्लोवाक् भाषायाम् अनुवादः कृतः वर्तते। एतैः प्रयत्नैः भारतीयसंस्कृतेः वैश्विकप्रभावस्यापि ज्ञानं भवति। एतत् अस्माकं कृते अभिमानस्य विषयः अस्ति यत् सम्पूर्णे विश्वे कोटिशः जनाः सन्ति येषां हृदयेषु भारतं निवसति इति। मम प्रियाः देशवासिनः, इदानीम् अहं भवतः समक्षं देशस्य एकम् एतादृशं साफल्यं प्रकटयितुम् इच्छामि यत् श्रुत्वा भवन्तः प्रसन्नाः गर्वान्विताश्च भविष्यन्ति। यदि भवन्तः न तथा कृतवन्तः तर्हि सम्भवतः भवन्तः अपि पश्चात्तापपीडिताः भविष्यन्ति। कतिपयमासेभ्यः पूर्वम् अस्माभिः एक पेड़ माँ के नाम इति अभियानम् आरब्धमासीत्। अभियानेऽस्मिन् सम्पूर्णराष्ट्रात् जनाः उत्साहेन भागम् अगृह्णन्। एतत् कथयन् अहम् अतीव प्रसन्नोऽस्मि यत् इदमभियानं शतकोटिवृक्षाणां रोपणस्य महत्त्वपूर्णं सोपानम् आतिक्रमदिति। शतकोटिवृक्षाः तेऽपि केवलं 5 मासेषु एव। एतदस्माकं देशवासिनाम् अविश्रान्तप्रयासैः एव साध्यमजायत। अनेन विषयेण सम्बद्धं किमपि अन्यत् प्रसङ्गम् अपि ज्ञात्वा भवन्तः गर्वान्विताः भविष्यन्ति। एक पेड़ माँ के नाम इति अभियानम् अधुना विश्वस्य अन्येषु देशेषु अपि प्रसारितमस्ति। यदा अहं गयानादेशे आसं तत्रापि इदम् अभियानं दृष्टवान्। तत्र अहं गयानादेशस्य राष्ट्रपतिना डॉक्टर इरफान अली इत्यनेन तस्य पत्न्या मात्रा परिजनैश्च सह एक पेड़ माँ के नाम इति अभियाने सम्मिलितः अभवम्। मित्राणि, अभियानमिदं देशस्य विभिन्नेषु भागेषु सातत्येन प्रचलति। मध्यप्रदेशस्य इन्दोरनगरे एक पेड़ माँ के नाम इति अभियानान्तर्गतं वृक्षारोपणस्य कीर्तिमानः निर्मितः अस्ति। 24 होरासु 12 लक्षतोऽधिकाः वृक्षाः रोपिताः। अस्य अभियानस्य कारणेन इन्दोरनगरस्य रेवती पर्वताख्यं वन्धीभूतक्षेत्रं सम्प्रति हरितक्षेत्रत्वेन परिवर्त्यते। राजस्थानस्य जैसलमेर नगरे अनेन अभियानेन अद्वितीयः कीर्तिमानः निर्मितः अस्ति। अत्र महिलानाम् एकः समूहः एकहोरायां 25,000 वृक्षान् रोपितवान्। मातरः मातुः नाम्ना वृक्षान् रोपितवत्यः, अन्यान् च प्रेरितवत्यः। अत्र एकस्मिन् स्थाने 5,000 जनाः मिलित्वा वृक्षान् रोपितवन्तः, यद्धि स्वयमेव कीर्तिमदस्ति। एक पेड़ माँ के नाम इति अभियानान्तर्गतं बहव्यः सामाजिक संस्थाः
स्थानीय आवश्यकतानुसारं वृक्षान् रोपयन्त्यः सन्ति। एतदर्थं ताः एकां पर्यावरणव्यवस्थां विकासयितुं प्रयतमानाः सन्ति। अतः एताः संस्थाः यदि कस्मिंश्चित् स्थाने औषधीयवृक्षान् रोपयन्ति तर्हि अन्यत्र पक्षिणां निवासार्थं वृक्षान् रोपयन्ति। बिहारराज्ये जीविकाख्यस्य स्वयं साहाय्य समूहस्य महिलाः 75 लक्षं वृक्षान् रोपयितुम् अभियानं चालयन्ति। एतासां महिलानां ध्यानं फलवृक्षेषु वर्तते, येन आगामिनि काले अपि आयमपि अर्जयितुं शक्यते। मित्राणि, अभियानेऽस्मिन् सम्मिल्य कोऽपि जनः स्वमातुः नाम्ना वृक्षस्य रोपणं कर्तुं शक्नोति। यदि माता भवता सह अस्ति तर्हि भवान् तया सम्मिल्य वृक्षारोपणं कर्तुं शक्नोति। अन्यथा भवान् तस्याः छायाचित्रं संगृह्य अस्य अभियानस्य सहभागी भवितुं शक्नोति। भवन्तः mygov.in इत्यत्र वृक्षेण सह स्वस्य सेल्फी इत्याख्यं स्वीयछायाचित्रमपि स्थापयितुं शक्नुवन्ति। माता अस्मत्कृते यत् करोति तेन ऋणेन वयं कदापि मुक्ताः भवितुं न शक्नुमः, परन्तु मातुः नाम्ना वृक्षस्य नामकरणं कृत्वा वयं तस्याः उपस्थितिं सर्वदा सजीवां कर्तुं प्रभवामः। मम प्रियाः देशवासिनः, भवन्तः सर्वे बाल्ये स्वगृहस्य छदे उपरि वृक्षानुपरि वा गौरैया इति उत वा स्पैरो इत्याख्यस्य पक्षिणः कलरवम् अवश्यमेव श्रुतवन्तः स्युः। पक्षिरेषः तमिळ मलयाळं भाषयोः कुरुवि इति नाम्ना, तेलुगु भाषायां पिच्चुका इति नाम्ना, कन्नड भाषायां गुब्बी इति नाम्ना च प्रसिद्धः अस्ति। प्रत्येकस्यां भाषायां प्रत्येकस्यां संस्कृतौ च अनेन पक्षिणा सम्बद्धाः स्वकीयाः कथाः वर्तन्ते। अस्माकं परितः जैव विविधतायाः संरक्षणे गौरैया इत्यस्य अतीव महत्वपूर्णं योगदानं वर्तते। परन्तु अद्यत्वे नगरेषु गौरैया पक्षिणः विरलतया दृश्यन्ते। नगरीकरणस्य वृद्धित्वात् गौरैया अस्मद्दूरं गता अस्ति। अद्यतनसन्तते बहवः बालाः तादृशाः सन्ति ये गौरैया इत्यमुं केवलं चित्रेषु चलचित्रेषु वा दृष्टवन्तः। एतादृशानां बालानां जीवने अस्य प्रियपक्षिणः पुनरागमनाय केचन अद्वितीयाः प्रयत्नाः कृताः सन्ति। चेन्नैनगरस्य कूडुगल संस्थया गौरैया पक्षिणः जनसंख्यां विवर्धयितुं विद्यालयस्य बालाः योजिताः वर्तन्ते। संस्थानस्य जनाः विद्यालयान् प्रति गत्वा बालकान् कथयन्ति यत् गौरैया पक्षी दैनन्दिनजीवने कियान् महत्वपूर्णा अस्ति इति। एताः संस्था बालकेभ्यः गौरैया नीडं निर्मातुं प्रशिक्षणं ददति। अस्य कृते संस्थानस्य जनाः बालकान् लघुकाष्ठगृहं निर्मातुं शिक्षयन्ति, यत्र गौरैया इत्यस्यै निवासभोजनयोः व्यवस्था क्रियते। एतानि गृहाणि तादृशानि सन्ति यानि कस्यापि भवनस्य बाह्यभित्तौ वृक्षस्य उपरि वा स्थापयितुं शक्यन्ते। बालकाः उत्साहेन अभियानेऽस्मिन् भागम् अगृह्णन् गौरैया इत्यस्य कृते महत्यां संख्यायाम् आश्रयनिर्माणं च आरभन्त। गत 4 वर्षेषु एषा संस्था गौरैया पक्षिणां कृते तादृशानि 10,000 निवासस्थानानि सज्जीकृतवती। कूडुगल न्यासस्य अनेन उपक्रमेण क्षेत्रं परितः गौरैया पक्षिणां संख्या वर्धमाना अस्ति। यदि भवानपि स्वं परितः एतादृशान् प्रयत्नान् करोति तर्हि गौरैया पुनः अस्माकं जीवनस्य अङ्गीभूतः पक्षी अवश्यमेव भविष्यति। मित्राणि, कर्णाटकस्य मैसूरुनगरस्य एका संस्था बालानां कृते अर्ली बर्ड इत्याख्यम् अभियानम् आरभत। एषा संस्था बालकेभ्यः पक्षिणां विषये शिक्षयितुं विशेषप्रकारकं पुस्तकालयं चालयति। न केवलम् एतावदेव, बालकेषु प्रकृतिविषये दायित्वबोधं प्रवर्तयितुं नेचर एजुकेशन किट इति पुटकमपि सज्जीकृतमस्ति। अस्मिन् पुटके बालानां कृते कथापुस्तकानि, क्रीडाः, कार्यपत्राणि, जिक्सा पजल्स इत्याख्या प्रहेलिकाश्च सन्ति। एषा संस्था नगरस्य बालकान् ग्रामान् प्रति नयति, तान् पक्षिणां विषये शिक्षयति च। अस्याः संस्थायाः प्रयत्नैः बालकाः अनेक प्रजातीनां पक्षिणां परिचयं प्राप्तुम् आरभन्त।
मन की बात कार्यक्रमस्य श्रोतारः अपि एतादृशैः प्रयत्नैः बालकेषु स्वपरिसरं द्रष्टुं तज्ज्ञातुं च भिन्नदृष्टिं विकासयितुं शक्नुवन्ति। मम प्रियाः देशवासिनः, भवन्तः दृष्टवन्तः स्युः यत् यदा यः कोऽपि सर्वकारीयकार्यालयः इति वदति तदा भवतः मनसि सञ्चिकानां सङ्कलनचित्रं निर्मीयते। भवन्तः एतत् चलच्चित्रेषु दृष्टवन्तः स्युः। सर्वकारीयकार्यालयविषयेऽस्मिन् हास्यव्यङ्ग्यादयः क्रियन्ते। एतेषु पञ्जिकाराशिषु नैकाः कथाश्च लिखिताः सन्ति। वर्षाणि यावत् एताः सञ्चिकाः कार्यालयेषु सन्त्यः धूलेन पूरिताः भवन्ति स्म। तत्र अस्वच्छता वर्धते स्म। एतादृशानां दशकेभ्यः पुरातनानां पञ्जिकानाम् अवकरभूतानां च सञ्चिकानां निष्कासनाय विशेष स्वच्छताभियानम् आरब्धमस्ति। अनेन अभियानेन सर्वकारीय विभागेषु अद्भुतानि परिणामजातानि प्राप्तानि सन्ति इति ज्ञात्वा भवन्तः प्रसन्नाः भविष्यन्ति। सम्प्रति स्वच्छतायाः कारणेन कार्यालयेषु बहुस्थलं रिक्तं वर्तते। अनेन कार्यालयेषु कार्यं कुर्वत्सु जनेषु स्वामित्वस्य अनुभूतिरपि सञ्जागृता अस्ति। ते स्वकार्यस्थलं स्वच्छं स्थापयितुमपि गभीराः अभवन्। मित्राणि, भवद्भिः बहुधा वयः वरिष्ठेभ्यः श्रुतं स्यात् यत् यत्र स्वच्छता भवति तत्रैव भगवत्या लक्ष्म्याः निवासः भवति इति। अत्र कचरे से कांचन इत्युक्ते अवकरात् कांचनस्य विचारः अतीव पुरातनः अस्ति। देशस्य अनेकेषु भागेषु युवकाः निष्प्रयोजनानि इति मन्यमानानि वस्तूनि स्वीकृत्य अपशिष्टात् काञ्चनं कुर्वन्तः वर्तन्ते। ते विविधाश्च नवकल्पनाः कुर्वन्तः सन्ति। ते धनम् अर्जयन्ति, वृत्तिं च कल्पयन्तः सन्ति। एते युवकाः स्वीयप्रयासैः सुस्थिरजीवनशैल्याः अपि प्रोत्साहनं कुर्वन्तः वर्तन्ते। मुम्बैनगरस्य द्वयोः कन्ययोः अयं प्रयासः यथार्थतया प्रेरकः अस्ति। अक्षरा प्रकृति इति नाम्नी एते द्वे कन्ये अवशिष्टवस्त्रांशैः अत्याधुनिकानि वस्तूनि निर्मीयेते। भवन्तः अपि जानन्ति यत् वस्त्राणां कर्तनसञ्चयनकाले यत् वस्त्रांशं निर्गच्छति तत् अपशिष्टरूपेण निक्षिप्तं भवति। अक्षरा प्रकृति इत्येतयोः समूहः समानवस्त्राणाम् अपशिष्टं फैशन उत्पादरूपेण परिवर्तयति। अपशिष्टैः निर्मितानि शिरस्त्राणानि सञ्चिकाश्च अनुक्षणमेव विक्रीयन्ते। सखायः स्वच्छतामालक्ष्य उत्तरप्रदेशस्य कानपुरे अपि उत्तमः प्रकल्पः आरब्धः। अत्र केचन जनाः प्रतिदिनं प्रातःकालीनं भ्रमणं कुर्वन्तः गङ्गाघट्टेभ्यः प्लास्टिक् इति अविघट्टपदार्थान् अथ अन्यान् अवकरान् उत्थापयन्ति। कानपुर ब्लॉगर्स ग्रुप इति एतस्य समूहस्य नाम अस्ति। कानिचन मित्राणि संयुज्य एतस्य प्रकल्पस्य आरम्भं कृतवन्तः। शनैः शनैः जनसहभागितापरः एषः प्रकल्पः महाभियानरूपः संवृत्तः। नगरस्य अनेके जनाः अत्र संयुक्ताः अभवन्। एतस्य समूहस्य सदस्याः अधुना आपणेभ्यः गृहेभ्यः चापि अवकरान् उत्थापयन्ति। संकलितेन अवकरेण च पुनर्निर्मितिकेन्द्रे ट्री गार्ड अर्थात् वृक्षरक्षण कवचानि निर्मीयन्ते। नाम एतस्य समूहस्य सदस्याः अवकरेण निर्मितैः वृक्षरक्षण कवचैः पादपानाम् अपि सुरक्षां कुर्वन्ति। सखायः लघुप्रयासैः कथं महती सफलता आप्यते इत्येतत् ज्ञातुम् उदाहरणरूपा असमराज्यस्य इतिशा अपि वर्तते। इतिशायाः अध्ययनं दिल्ली पुणे नगरयोः संवृत्तम्। एषा कार्पोरेट जगतः चाकचिक्ययुतं जीवनं परित्यज्य अरुणाचल प्रदेशस्य सांगति इति उपत्यकां मार्जितुम् उद्युक्ता वर्तते। पर्यटककारणेन तत्र अधिकमात्रायां प्लास्टिक् निर्मितः अवकरः एकत्रितः जायमानः वर्तते। तत्र स्थिता नदी या कदाचित् शुद्धा आसीत् सा अपि प्लास्टिक् अपशिष्टेन प्रदूषिता अवर्तत। एतत् सर्वमपि मार्जितुम् इतिशा स्थानीयजनैः सह मिलित्वा कार्यं कुर्वती वर्तते। तस्या समूहवर्तिनः जनाः तत्र आगतान् पर्यटकान् जागरूकान् कुर्वन्ति अथ प्लास्टिक् निर्मितम् अपशिष्टम् एकत्रयितुं सम्पूर्णायाम् उपत्यकायां वंशनिर्मितान् अवकरकण्डोलान् स्थापयन्ति। सखायः एतादृशैः प्रयासैः भारतस्य स्वच्छताभियानं गतिं प्राप्नोति। एतच्च सततं प्रवर्तनीयम् अभियानं वर्तते।
भवतां समीपवर्ती क्षेत्रे अपि एतादृशं किमपि अवश्यं जायमानं स्यात्। भवन्तः एतादृशानां प्रयासानां विषये माम् अवश्यं लिखन्तु। सखायः मन की बात इत्यस्य कार्यक्रमस्य अङ्केऽस्मिन् एतावदेव। अहं तु सर्वदा भवतां प्रतिक्रियापत्राणां परामर्शानां च प्रतीक्षां करोमि। प्रतिमासम् आप्यमानाः भवदीयाः सन्देशाः माम् इतोपि उत्तमं कर्तुं प्रेरयन्ति। अग्रिमे मासे वयं पुनः मेलिष्यामः। मन की बात प्रसारणस्य इतोपि एकेन अङ्केन सह देशस्य देशवासिनां च नूतनोपलब्धिभिः सह। तावत् भवद्भ्यः सर्वेभ्यः देशवासिभ्यः मदीयाः अनन्ताः शुभकामनाः। बहुशः धन्यवादश्च। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।